नमो भगवते वासुदेवाय। श्रीशुक उवाच अथ कृष्णश्च रामश्च कृतशौचौ परन्तप मल्लदुन्दुभिर्निर्घोषं श्रुत्वा द्रष्टुमुपेयतुः रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम् अपश्यत्कुवलया पीडं कृष्णोऽम्बष्ठप्रचोदितम् बद्ध्वा परिकरं शौरिः समुह्य कुटिलालकान् उवाच हस्तिपं वाचा मेघनादगभीरया अम्बष्ठाम्बष्ठमार्गन्नो देह्यपक्रममाचिरम् नो चेत् सकुञ्जरन्त्वाद्य नयामि यमसादनम् एवं निर्भर्त्सितोऽम्बष्ठः कुपितः कोपितङ्गजम् चोदयामास कृष्णाय कालान्तकयमोपमम् करेन्द्रस्तमभिद्रुत्य करेण तरसा गृहीत कराद्विगलितः सोमं निहत्याङ्घ्रिष्वलीयत सङ्क्रुद्धस्तमचक्षाणो घ्राणदृष्टिः स केशवम् परामृशत्पुष्करेण सप्रसह्य विनिर्गतः उच्छे प्रगृह्याति बलं धनुषः 25 विचकर्ष यथा नागं सुपर्ण इव लीलया सपर्यावर्तमानेन सव्यदक्षिणतोऽच्युतः बभ्रामभ्राम्यमाणेन गोवत्सेनेव बालकः ततोऽभिमुखमभ्येत्य पाणिना हत्यवारणम् प्राद्रवन् पातयामास स्पृश्यमानः पदे पदे सधावन् क्रीडया भूमौ पतित्वा सहसोत्थितः तं मत्वा पतितं क्रुद्धो दन्ताभ्यां सोहनत्क्षितिम् स्वविक्रमे प्रतिहते कुञ्जरेन्द्रोऽत्यमर्षितः चोद्यमानो महामात्रेः कृष्णमभ्यद्रवदृशा तमापतन्तमासाद्य भगवान् मधुसूदनः निगृह्य पाणिना हस्तं पातयामास भूतले पतितस्य पदाक्रम्य मृगेन्द्र इव लीलया दन्तमुत्पाट्य तेनेभं हस्तिपांश्चाहनद्धरिः मृतकन्द्विपमुत्सृज्य दन्तपाणिः समाविशत् अंसन्यस्तविषाणो शृङ्मदबिन्दुभिरङ्कितः विरूढस्वेदकणिकावदनाम्बुरुहो बभौ ऋतौ गोपैः कतिपयैर्बलदेवजनार्दनौ रङ्गं विविशतो राजन् गजदन्तवरायुधौ मल्लानामशनिर्नृणान्नरवरस्त्रीणां स्मरो मूर्तिमान् गोपानां स्वजनो सतां क्षितिभुजां शास्तास्वपित्रोः शिशुः मृत्युर्भोजपतेर्विराडविदुषां तत्त्वं परं योगिनां वृष्णीनां परदेवतेति विदितो रङ्गं गतः साग्रजः हतं कुवलया पीडं दृष्ट्वा तावपि दुर्जयौ कंसो मनस्व्यपि तदा भृशमुद्विविजे नृप तौ रेजतौ रङ्गगतौ महाभुजौ विचित्रवेषाभरणस्रगम्बरौ यथा नटावुत्तमवेषधारिणौ मनः क्षिपन्तौ प्रभया निरीक्षतावुत्तमपूरुषौ जनामञ्चस्थिता नागरराष्ट्रका नृप प्रहर्षवेगोत्कलिते क्षणाननाः पपुर्नतृप्ता नयनैस्तदाननम् पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां श्लिष्यन्त इव बाहुभिः ऊचुः परस्परं ते वै यथा दृष्टं यथा श्रुतं तद्रूपगुणमाधुर्यप्रागल्भ्यस्मारिता इव एतौ भगवतः साक्षाद्धरेर्नारायणस्य हि अवतीर्णाविहांसेन वसुदेवस्य वेश्मनि एष वै किल देवक्याञ्जातो नीतश्च गोकुलम्
कालमेतं वसन्गूढो ववृधे नन्दवेश्मनि पूतनानेन नीतान्तं चक्रवातश्च दानवः अर्जुनो गुह्यकः केशी धेनुकोऽन्ये च तद्विधाः गावः सपाला एतेन दावाग्नेः परिमोचिताः कालियो दमितः सर्प इन्द्रश्च विमदः कृतः सप्ताहमेकहस्तेन धृतोऽद्रिप्रवरो मुना वर्षवाताशनिभ्यश्च परित्रातञ्च गोकुलम् गोप्योऽस्य नित्यमुदितहसितप्रेक्षणं मुखम् पश्यन्त्यो विविधांस्तापांस्तरन्ति स्माश्रमं मुदा वदन्त्यनेन वंशोऽयं यदोः सुबहुविश्रुतः श्रियं यशो महत्त्वं च लप्स्यते परिरक्षितः अयं चास्याग्रजः श्रीमान् रामः कमललोचनः प्रलम्बो निहतो येन वत्सको ये बकादयः जनेष्वेवं ब्रुवाणेषु तूर्येषु निनदत्सु च कृष्णरामौ समाभाष्य चाणूरो वाक्यमब्रवीत् हे नन्दसूनो हे राम भवन्तौ वीरसम्मतौ नियुद्धकुशलौ श्रुत्वा राज्ञाहूतौ दिदृक्षुणा प्रियं राज्ञः प्रकुर्वन्त्यः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा विपरीतमतोऽन्यथा नित्यं प्रमुदिता गोपा वत्सपाला यथा स्फुटम् वनेषु मल्लयुद्धेन क्रीडन्तश्चारयन्ति गाः तस्माद्राज्ञः प्रियं यूयं वयं च करवामहे भूतानि नः प्रसीदन्ति सर्वभूतमयो नृपः तन्निशम्याब्रवीत् कृष्णो देशकालोचितं वचः नियुद्धमात्मनोऽभीष्टं मन्यमानोऽभिनन्द्य च प्रजाभोजपतेरस्य वयं चापि वनेचराः करवामप्रियं नित्यं तन्नः परमनुग्रहः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितं भवेन्नियुद्धं मा धर्मस्पृशेन्मल्लसभासदः चाणूर उवाच न बालो न किशोरस्त्वं बलश्च बलिनाम्बरः लीलये भो हतो येन सहस्रद्विपसत्त्वभृत् तस्माद्भवद्भ्यां बलिभिर्योद्धव्यन्नानयोऽत्र वै मयि विक्रमवार्ष्णेयबलेन सह मुष्टिकः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कुवलयापीडवधो नाम 43 सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।